आञ्जनेयः कथं वा समुद्रम् अपारयत्। तृतीयभागः। शतेन श्लोकैः मैनाकवृत्तान्तम् उक्तवन्तम् आदिकविं वाल्मीकिं वयम् इदानीम् अनुसरामः। देवाः ऋषयः च रामदूतस्य आञ्जनेयस्य पराक्रमं दृष्ट्वा तुष्टाः। तत् शौर्यं पुनरपि द्रष्टुकामाः ते सुरसाम् आश्रितवन्तः। सुरसा दक्षपुत्री नागमाता च। सूर्यसङ्काशां तां देवाः अवदन् वक्त्रं दंष्ट्राकरालं पिङ्गाक्षं च घोरं राक्षसं रूपं च स्वीकुरु। हनूमतः मार्गे मुहूर्तं विघ्नम् आचर। ततः सः विजयं प्राप्नुयात् अथवा सः विषादं गच्छेत्। वयं तस्य पराक्रमं द्रष्टुम् इच्छामः इति। देवैः उपकृता सुरसा तेषां प्रार्थनाम् अङ्गीकृत्य हनूमतः मार्गे बृहदाकारं स्वीकृत्य तम् आवृतवती। सिंहस्य मुखं मृगाः स्वेच्छया न प्रविशन्ति इति तु स्वाभाविकं, परन्तु सुरसा हनूमन्तं सूचयति, अहं धात्रा दत्तवरा अस्मि। मम उद्घाटितस्य मुखस्य समीपे यः कोऽपि भवेत् सः मम भोजनं भवेत् इति। त्वम् अद्य भगवता दत्तः मम आहारः असि, प्रविश मम मुखम् इति। एवं सूचितः आञ्जनेयः रामकार्यविषयं तां बोधितवान्। अहं मैथिलीं दृष्ट्वा रामकार्यं समाप्य स्वयं तव मुखं प्रवेक्ष्यामि इति। ब्रह्मणः वरः न उल्लङ्घनीयः, अतः मम मुखं प्रविश्य गच्छ इति अवदत् सुरसा। क्रुद्धः हनुमान् तां भाययति। मद्धरणयोग्यं कुरु तव मुखम् इति वदन् स्वं दशयोजनायतं सुरसा समम् आकारं वर्धितवान्। उभौ अपि स्पर्धमानौ परस्परम् अतिक्रामन्तौ पर्यायेण अवर्धयेताम्। हनूमतः वर्धनं दृष्ट्वा सुरसायाः आस्यं 20 आयतम् अभवत्। ततः हनूमान् 30 गतः। ततः क्रमशः द्वयोः वर्धनं 40, 50, 60, 70, 80, 90, 100 इति योजनैः आञ्जनेयः रूपं सुरसा मुखं च वर्धितवन्तौ। बुद्धिमतां वरिष्ठः इति योग्यं कीर्तिं प्रमाणीकुर्वन् इव आञ्जनेयः यस्मिन् क्षणे सुरसायाः मुखं 100 आयतम् अभवत् तदा सकृत् स्वं मेघवत् अङ्गुष्ठमात्रं संक्षिप्य मुहूर्तं सुरसायाः मुखं प्रविश्य बहिः आगतवान्। बहिः च आगत्य वानरोत्तमः दाक्षायणीं वन्दनापूर्वं सूचितवान्, नमः तुभ्यं देवी, ब्रह्मदेवस्य वरः न लोपितः। इदानीम् अग्रे रामकार्ये मया प्रवर्तनीयम् इति। सन्तुष्टा नागमाता सुरसा निजरूपं धृत्वा अञ्जनापुत्रं रामकार्यसिद्ध्यर्थम् आशीर्वचनैः अन्वगृह्णात्। अग्रे गमनाय च अनुमतिं दत्तवती। मारुतिः पुनः अग्रे गमने मतिम् अकरोत्। आञ्जनेयस्य एतं तृतीयं पराक्रमं दृष्ट्वा सर्वाणि भूतानि साधु साधु इति हर्षोद्गारम् अकुर्वन्। वयमपि तस्य कौशलं चातुर्यं पराक्रमं च दृष्ट्वा मोदामहे। ईदृशः हनुमान् अस्माकं पार्श्वे यदि वर्तते तर्हि वयमपि बृहन्ति कार्याणि साधयितुं शक्नुमः। परन्तु
कथं वयं मनुष्याः वायुपुत्रम् अस्माकं समीपे आनयामः, स्थापयामः च। स्मरणमात्रेण वयं तत् साधयितुं शक्नुमः किल। तत्सूचकः श्लोकः तु अस्ति, बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणाद् भवेत्।